अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। लोकसभायाम् अद्य विधिमन्त्री उपस्थापयेत् नवविंशत्युत्तरैकशततमं संविधानसंशोधनविधेयकम्। एतस्मिन् विधेयके एकः देशः एकं निर्वाचनम् इत्येतस्य अस्ति प्रस्तावः। तावत् भाजपादलेन निजसांसदाः संसदि उपस्थातुं परामृष्टाः। राजस्थान प्रशासनस्य प्रथमे वर्षपूर्ति समारोहे उपस्थितः स्यात् प्रधानमन्त्री नरेन्द्र मोदी। जयपुरस्य दादिया स्थले असौ 46,सहस्राधिक-400 कोटि मूल्यस्य विकासकार्याणामपि कुर्यात् शुभारम्भम्। दिल्ली तन्निकटवर्तिषु क्षेत्रेषु अपि पुनः वायुगुणवत्तासूचकाङ्कः निम्नस्तरं प्राप्तः। सम्बद्धा सञ्चेतना प्रवर्तिता। भीषणशीतप्रकोपकारणात् तावत् यत्र कुत्रचित् स्थलेषु विद्यालयसमयः परिवर्तितः, तत्रैव कुत्रचित् स्थलेषु अन्तर्जालमाध्यमेन प्रचालयिष्यन्ते कक्षाः। ज्ञानवापी प्रकरणे अद्य शीर्षन्यायालये भवेत् वादश्रवणम्। मुस्लिमपक्षद्वारा एएसआई इति द्वारा च प्रस्तुतं स्यात् प्रत्युत्तरम्। हिन्दूपक्षानुसारं वजूखाना इत्यत्र स्थले प्रतिष्ठितमस्ति शिवलिङ्गम्। अपि च क्रीडावार्तायां मुम्बई क्रीडाङ्गणे भारत वेस्ट इण्डीज इत्यत्र महिलादलमध्ये खेलिता स्यात् द्वितीया 20-20 स्पर्धा। भारतं तावत् जयेन समम् अग्रत्वं प्राप्तुं प्रयतेत। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य राजस्थानं गच्छेत्। तत्र हि असौ राजस्थान प्रशासनस्य एकवर्षपूर्तिमुपलक्ष्य आयोज्यमाने एक वर्ष परिणाम उत्कर्ष इति कार्यक्रमे उपस्थितः स्यात्। अत्रान्तरे प्रधानमन्त्री तत्र राजस्थानवासिभ्यः अनेकासां विकासपरियोजनानाम् उपहारमपि प्रदद्यात्। अत्र क्रमे अनेकाभिः परियोजनाभिः सममेव जयपुरस्य दादिया स्थले असौ प्रायः 46,000,400 कोटि मूल्यस्य 24 विकासकार्याणामपि शुभारम्भं कुर्यात्। तावत् राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य प्रभृति 21 दिनाङ्कं यावत् आन्ध्रप्रदेश तेलङ्गाना इति राज्यद्वयस्य यात्रां कुर्यात्। निजयात्रावधौ राष्ट्रपतिः अद्य आन्ध्रप्रदेशस्य मंगलगिरि स्थितस्य एम्स इति चिकित्सालयस्य दीक्षान्तसमारोहे उपस्थिता भवेत्। एतदतिरिच्य असौ डिसेम्बर मासस्य 18 दिनाङ्के अर्थात् श्वः निलयं, बोलारं, सिकन्दराबाद इति स्थलेषु विभिन्नानाम् उपक्रमाणाम् उद्घाटनं, शिलान्यासं च करिष्यति। सममेव राष्ट्रपतिः डिसेम्बर मासस्य 20 दिनाङ्के सिकन्दराबाद स्थले स्थिताय कॉलेज ऑफ डिफेन्स मैनेजमेंट इत्येतस्मै ध्वजं प्रदास्यति। तत्रैव तद्दिने सायं राष्ट्रपतिवर्या राज्यस्य गणमान्यान् प्रमुखनागरिकान्, शिक्षाविदः च समेत्य अन्यजनान् अपि निलयम् इत्यत्र मेलिष्यति। राज्यसभायाम् अद्य संविधानस्य भारतीय संविधानस्य 75 वर्षाणां गौरवपूर्णयात्रायां समारब्धचर्चा अग्रेसरेत्। चर्चारम्भं ह्यः वित्तमन्त्रिपदासीना निर्मला सीतारमणः कृतवती। सहैव पक्षविपक्षस्य नैकसांसदाः एतस्यां स्वविचारान् उपस्थापितवन्तः। अद्य चर्चासारणात् प्राक् उच्चसदने प्रसिद्धाय मुरज्वादकाय उस्ताद जाकिर हुसैन इत्येतस्मै श्रद्धाञ्जलिः अर्प्येत। लोकसभायाम् अद्य संविधानविधेयकं 20-24-1विंशत्युत्तरैकशततमं संशोधनं प्रस्तोतुं सूचीबद्धम् अस्ति। एतेन सहैव संघराज्यक्षेत्रे संशोधनविधेयकम् अपि उपस्थापितं स्यात्। अथापि वित्तमन्त्रिपदासीना निर्मला सीतारमणवर्या विनियोग संख्या 3 विधेयकं पारणाय प्रस्तुयात्। लोकसभायां तावत् अद्यतनकार्यसूच्यां संविधानस्य 29-उत्तरैकशततमं संशोधनपरं विधेयकं प्रस्तोतुं सूचीबद्धमस्ति। एतद् विधेयकं लोकसभा विधानसभा निर्वाचनयोः एकेन सह कारणाय प्रस्तावं कुरुते। एतेन प्रायः 34-उत्तर-2000 पश्चात् एकेन सह निर्वाचनं कारणाय प्रस्तावः अस्ति।
एतदर्थम् एका अधिसूचना नियततिथिः निर्धारिता स्यात्। एतदर्थं 23-द्विसहस्राब्दं यावत् भारतस्य भूतपूर्वस्य राष्ट्रपतेः रामनाथ कोविन्दस्य अध्यक्षतायाम् एका उच्चस्तरीयसमितिः संघटिता आसीत्। तया समित्या 24-द्विसहस्राब्दस्य मार्च मासिके 14 दिनाङ्के राष्ट्रपतये स्वसम्मर्शपराणि प्रतिवेदनानि प्रस्तुतानि आसन्, यानि प्रशासनेन स्वीकृतानि आसन्। आद्यचरणे लोकसभायाः केन्द्रशासितप्रदेशानां च विधानसभाः समेत्य तन्निर्वाचनं सहैव स्यात्। सम्मर्शानां कार्यान्वयनाय केन्द्रशासितप्रदेशसंशोधनविधेयकं प्रस्तावितमस्ति। काशी विश्वनाथ ज्ञानवापी मस्जिद इत्येतस्मिन् विवादप्रकरणे अद्य शीर्षन्यायालयः ज्ञानवापी मस्जिद प्रबन्धनसमितौ भारतीय पुरातत्व सर्वेक्षणे प्रवर्तिते पत्रके श्रवणं कुर्यात्। एतद्धि पत्रकं हिन्दू याचिकाकर्तॄणां याचिकायां प्रवर्तितमस्ति। जस्टिस् सूर्यकान्तस्य अध्यक्षतायुक्तं पीठम् एतस्य प्रकरणस्य वादश्रवणं करिष्यति इति अवधेयम्। श्रीलङ्कादेशस्य राष्ट्रपतिपदग्रहणानन्तरं स्वीय प्रथमक्रमिकभारतयात्रायाम् अनुराग कुमार दिसानायके इत्यसौ अस्ति। ह्यः प्रधानमन्त्री नरेन्द्रमोदिनं मिलित्वा द्विपक्षस्तरीयवार्तां कृतवान्। राष्ट्रपतिः अनुराग कुमार दिसानायक उक्तवान् यत् असौ स्वभूमेः प्रयोगं भारतधरां विरुध्य कस्मिंश्चिदपि गतिविधौ न कर्तुं दास्यति। प्रधानमन्त्री मोदी अपि श्रीलङ्कादेशाय सर्वविधसहायताम् उपलम्भनाय पुनः उक्तवान्। अथापि उभौ देशौ अन्तरा विभिन्नक्षेत्रेषु सहयोगं वर्धनाय सहमतिः अभवत्। भारतेन श्रीलङ्कादेशस्य जाफना ईस्टर्न इत्यनयोः विश्वविद्यालयोः 100% छात्रेभ्यः वार्षिकवित्तीयसहायतायाः माहो अनुराधापुर रेलवे सिग्नलिङ्ग् इत्येतस्मै परियोजनायै $14.9 मिलियन राशेः अनुदानसहायतायाः घोषणा कृता। सहैव उभयोः देशयोः आयकरसम्बद्धे राजकोषीयचौर्यं रोद्धुं द्विगुणितकराधानात् रक्षणाय श्रीलङ्कादेशस्य प्रशासनिकसेवकेभ्यः प्रशिक्षणक्षमतानिर्माणकार्यक्रमे सन्धिपत्राणि आदानप्रदानमपि अभवत्। अथापि भारते तस्य अद्य द्वितीयदिवसः अस्ति। शिक्षामन्त्री धर्मेन्द्र प्रधानः गतदिने नवदिल्ल्यां राष्ट्रियशैक्षिकानुसन्धानप्रशिक्षणपरिषदः NCERT इत्येतस्य सभागारभवनस्य निर्माणाय भूमिपूजनं कृतवान्। प्रायः 900 जनानां सम्मेलनक्षमता समन्वितः एषः सभागारः अग्रिमे वर्षद्वये निर्मितः भविष्यति। अत्रान्तरे धर्मेन्द्र प्रधानः NCERT इति परिषदः परिसरे निर्मितस्य गूगल लर्निंग सेंटर इति केन्द्रस्य उद्घाटनमपि कृतवान्। सममेव असौ राष्ट्रियसमेकितशिक्षकप्रशिक्षणकार्यक्रमस्य निष्ठा इत्याख्यस्य टीचर ट्रेनिंग मॉड्यूल इति शिक्षकप्रशिक्षणप्रारूपमपि विमोचितवान्। एतदतिरिच्य छात्रेभ्यः गृहे एव परिषदः पुस्तकानि प्रापयितुम् एकं सन्धिपत्रमपि हस्ताक्षरितं गतम्। अत्रान्तरे शिक्षामन्त्री धर्मेन्द्र प्रधानः उक्तवान् यत् 4, 5, 7, 8 कक्षासु अध्ययनरतेभ्यः छात्रेभ्यः NCERT इत्येतस्य नवानि पाठ्यपुस्तकानि अग्रिमशैक्षणिकसत्रात् प्रापयिष्यन्ते इति। NEP 2020 को इम्प्लीमेंट करने में जो प्रमुख आवश्यकता था, नई किताबें, नई कंटेंट, जो आज की समय को ध्यान में रखते हुए 21वीं सदी की आवश्यकता को पूरा करेगा। इस काम पे NCERT जुड़ा है। NCERT इस बीच में 15 कक्षा की 15 क्लासेस होंगे, बाल बाटिका 1 से लेके क्लास 12 तक। 15 ईयर्स ऑफ स्टूडेंटशिप जो रहेगा, उनमें से 7 क्लास की किताब ले आई है। इस बार शायद वो लोग और 4 क्लास की किताब अगले एकेडमिक ईयर से ले आएंगे, फिर और 4 साल की किताब फिर अगले एकेडमिक ईयर्स में ले आएंगे। ये सारे कामों को करने के लिए NCERT की इंटरनल कैपेसिटी भी बढ़े, इसीलिए एक ऑडिटोरियम उन्होंने प्लान किया है। आज उसका भूमि पूजन की शुभ अवसर था। राजधानी वार्तायां तावत् दिल्ली राष्ट्रिय राजधानी क्षेत्रे वायुगुणवत्ता सूचकाङ्कः गम्भीरश्रेणीं प्राप्तः। सूचकाङ्कः 450 अपि पारङ्गतः। एतेन सहैव दिल्ली राष्ट्रिय राजधानी क्षेत्रे ग्रैब 4 इति अधिनियमं प्रतिबन्धः सञ्जातः।
दिल्ल्यां प्राप्तः गम्भीरप्रदूषणं द्रष्टुम् अलभत। अथापि एतत्सम्बद्धा सञ्चेतना प्रवर्तिता अस्ति। भीषणशीतप्रकोपकारणात् तावत् यत्र कुत्रचित् स्थलेषु विद्यालयसमयः परिवर्तितः अस्ति, तत्रैव कुत्रचित् स्थलेषु अन्तर्जालमाध्यमेन कक्षाः प्रचालयिष्यन्ते इति निर्णीतम्। क्रीडावार्तायाम् अद्य द्वितीया 20-20 स्पर्धा मुम्बई क्रीडाङ्गणे भारत वेस्ट इण्डीज़ दलमध्ये महिला दलमध्ये खेलिता स्यात्। भारतं तावत् जयेन समम् अत्र अग्रत्वं प्राप्तुं प्रयतेत इत्यवधेयम्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।